व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फुटगृचिरे पुण्डरीके निषण्णः अम्लाश्रीरमृतवृषैरंशुप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशा। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। न धातुलोप आर्धधातुके इति सूत्रस्य व्याख्यानं चलति। यद्यपि अतीतदिने एतस्य व्याख्यानस्य पूर्णता संजाता, तथापि अत्र किञ्चित् विचारः अत्र अवशिष्टः वर्तते। स च एवं भूतः विचारः यत् एतस्य सूत्रस्य कात्यायनः प्रत्याख्यानं विदधाति, किं तत् प्रत्याख्यानं भवितुमर्हति न वा इति विचारः। यद्यपि यादृशं व्याख्यानं कात्यायनेन विहितं तदनुसारि व्याख्यानं वार्तिकानां भगवता भाष्यकारेण विहितं, तद्दृष्ट्या एतत् सूत्रं प्रत्याख्यातं भवति। किन्तु यदा एतत् सूत्रस्य प्रत्याख्यानं मन्यते तदा स्वयमेव भाष्यकारस्य यत् कथनं वर्तते यत् तत्र एतस्य व्याकरणशास्त्रीयस्य सूत्रस्य एकम् अक्षरमपि तत्र व्यर्थं नास्ति, सर्वमपि तत्र आवश्यकं वर्तते इति भगवता भाष्यकारेण तत्र व्याख्यातं भाष्यकारेण तत्र उक्तमस्ति यत् किमपि सूत्रादेः एकम् अक्षरमपि तत्र अनर्थकं नास्ति। प्रमाणभूत आचार्यो दर्भपवित्रपाणि शुचावकाशे प्रामुख उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म। तत्र शक्यं वर्णेनापि अनर्थकेन भवतु किं पुनीरता सूत्रेण इति यत् कथनं भगवता भाष्यकारेण वर्तते तस्य कथनस्य व्यर्थता स्यात्। यद्यपि नागेशभट्टः व्याख्याति यत् वेदांगत्वात् एतेषां सूत्राणां तत्र दृष्टम् अदृष्टं च प्रयोजनं वर्तते, यस्य दृष्टं प्रयोजनं नास्ति तस्यापि अदृष्टं प्रयोजनं वर्तते इति सर्वथा अनर्थकत्वं नास्ति प्रत्याख्यातेऽपि सूत्रे। किन्तु नियमः कश्चन वर्तते, संभवति दृष्टफलकत्वे अदृष्टफलकस्य अन्यायत्वात्। अतः अत्र न धातुलोप आर्धधातुक इत्यस्य दृष्टफलं भवितुमर्हति न वा इति विचारः प्रवर्तते। भाष्यकारः कात्यायनश्च अनारंभो वा इति तत्र वार्तिककारस्य वार्तिकं वर्तते। तेन अनारंभो वा पुनरस्य योगस्य न्यायः कथं वेभिदिता परिमृजका कुशुभिता संविदिता इति। अत्रापि अकार लोपे गते स्थानिद्भावात् गुणवृद्धि न भविष्यतः। यत्र स्थानिद्भावः नास्ति तदर्थम् अयोगः वक्तव्यः। क्व च स्थानिद्भावः नास्ति यत्र फलचोरादेशः अर्थात् लोलुवः कोकुवः मरीमृजः सरीसृपः।
अत्र लो लवीति पोपवीति मरिमृजीतीति विग्रहे अत्र नंदगुह प्रचादिभ्यः लुडिन्यचः इति सूत्रेण अत्र पचादित्वं मान मत्वा अत्र अच प्रत्ययः भवति। यंगोचि च इति सूत्रं यद् वर्तते तत्र अच प्रत्यय परे चकारात् अन्यस्मिन् प्रत्यय परे च यगः लोपं विदधाति। अत्र यगः लोपस्य सत्वात् अत्र स्थानिक भावः न भवितुमर्हति। तस्मात् हेतोः अत्र गुणवारणाय एतत् सूत्रं तत्र चरितार्थं भवति। तेन गुणस्य निषेधे अत्र उमगादेशे लोलुवः पोपुवः एवं तत्र गुणाभावे मरीमृजः सरीसृपः इत्यादि प्रयोगाः सिद्ध्यन्ति। अत्र भाष्यकारः पुनः अपि स्वपक्षतः एव कथयति अत्राप्यकारलोपे कृते तस्य स्तन्भात् गुणवृद्धिः न भविष्यतः अर्थात् लोलुवः पोपुवः इत्यत्र गुण मरीमृजः इत्यत्र वृद्धिः। एवं रूपेण समादधाति। उच्यते लुकि कृतेऽपि न प्राप्नोति अर्थात लुकि कृते अनवकाशत्वात् रंगत्वाच्च लुकि कृतेऽपि लोपः न प्राप्नोति। एवं यतोहि तत्र लुक भवति लुकः सत्वात् अत्र स्थानभावः न भवितुमर्हति फलतः अत्र गुणवृद्धिः न भविष्यति। अत्र प्रश्नः भवति किं करणीयम् अत्र लोपः करणीयः अथवा तत्र लुक् करणीयः एतस्मिन् विषये प्रत्वाल्लोपः इत्युक्तवान् भाष्यकारः। अनन्तरं पुनः उच्यते नित्यः लुक् कृतेऽपि अल्लोपे प्राप्नोति अकृते प्राप्नोति। तदा भाष्यकारः लुगप्य नित्यः कथम अन्यस्य कृते लोपे प्राप्नोति अन्यस्य कृते शब्दान्तरस्य प्राप्नुवन् विधिर्नित्यो भवति। अनवकाशस्तर्हि लुक् अनवकाशः भवति। यतोहि यदा सर्वत्र एवमेव स्यात् तर्हि यमोच्य सूत्रस्य कुत्रापि प्रवृत्तिरेव न स्यात्। अतः अनवकाशः विधिरपवादः अवादत्वात् प्रवाद्य अत्र भविष्यति। अत्रोच्यते सावकाशः लुक् कः अवकाशः अवशिष्टः। अत्र काचन अरुचि सूच्यते भगवता भाष्यकारेण। यतोहि समान विषये तत्र उत्सर्गापवाद व्यवस्था भवति। अत्र भिन्न विषयो नाम अत्र लुग् भवति संपूर्णस्य यङ्गः लोपः भवति केवलम् अकारमात्रस्य। अतः अत्र भिन्न विषयत्वात् अत्र ये न प्राप्ति इति न्यायस्य अप्रवृत्तेः अत्र अपवादत्वं न भवितुमर्हति। फलतः अत्र अन्तरङ्गत्वात् अत्र यङ्गः लोपः भवति। अतः तत्र अन्तरङ्गत्वात् यकारस्य लोपे कृते लोलुवः पोपुवः इत्यादिषु स्थलेषु परिमृजः सरीसृपः इत्यादिषु स्थलेषु तत्र गुणवृद्धिवारणाय एतस्य सूत्रस्य आवश्यकता सिद्ध्यते। इति सर्वं मनसि निधाय भाष्यकारः अथापि कथंचित् अनवकाशः लुक् स्यात् एवपि न दोषः अल्लोपे योग विभागः करिष्यते अतो लोपः ततः यस्य लोपो भवति अत इत्येव किमर्थमिदं लुकं वक्ष्यति तद्बाधनार्थं ततः हलः उत्तरस्य यस्य लोपः भवति अर्थात् अतो लोपः यस्य हलः इति सूत्रद्वयम्। तत्र पूर्वम् अतो लोपः इति एकः योगः यस्य इति एकः योगः हलः इति तृतीयः योगः। एवं रूपेण यकारस्य सर्वस्य लोपे अत्र
यस्य च लोपः भविष्यति। एवं अत्र यस्य लोपे सति अत्र न कश्चन दोषः। अत्र यंगोचि च इति यकाराकार समुदाय संयोगः निर्दिष्टस्य विवक्षित्वात् अवयवे च यंग व्यपदेशस्य गौणत्वात् इति भावः इति कैयटः लिखति। एतस्य गौणत्वम् अत्र खण्डयति। वस्तुतः यद उद्देश्यं भवति तस्यैव ग्रहणं क्रियते। यंगोच च इति सूत्रेण तत्र यंग इति समुदायः विवक्षितः, न तु केवलं यकारमात्रम्। अतएव अत्र कैयटः यंगोच इत्यत्र यकाराकार समुदाय संयोगः निर्दिष्टः विवक्षित्वात् अवयवे च यंग व्यपदेशः यः भविष्यति आरोपात् भविष्यति। आरोपात् नाम एकदेश विकृतमनन्वत् इति मत्वा तेन सह गौणः एव स्यात्। तो गौण मुख्य कार्य संपत्ति इति रीत्या अत्र यंगोच इति सूत्रेणैव लोपः स्यात्। तत्र यकारस्य लोपस्य यत् कथनं भगवता भाष्यकारेण विहितं कात्यायन दृष्टा तत्समीचीनं नास्ति इति कैयट कथनेन सूच्यते। यद्यपि नागेशभट्टः तत्र प्रत्याख्यान पक्षमेव अंगीकरोति, सः सम्यक्तया व्याख्यातवान्। ये पक्षाः तत्र यंग लोप विषये वर्तन्ते तेषां तत्र निवारणमपि कृतवान्। तथापि जंगमः इति यः प्रयोगः वर्तते, जंगम्यते इति जंगमः, अत्रापि यकारस्य लोपः प्राप्नोति। एतस्मिन् विषये सः कथयति जंगम इत्यादौ तु उक्तयुक्तः समुदाय लुगेव इति न दोषः। एवं रूपेण तत्र समादधाति। अत्र केवलं तत्र सूत्र प्रत्याख्यान विषये अतो लोपः यस्य हलः इत्यादि सर्वस्य विचारः यः वर्तते यकार लोपार्थम न धातु लोपार्थ इति खण्डनार्थम तदपि समीचीनं नास्ति। यंगोचि च इति सूत्रस्य वैयर्थ्यापत्तिः स्यात्, तथापि अच ग्रहणस्य वैयर्थ्यापत्तिः स्यात्। समाद्धेतोः एतस्य सूत्रस्य तथा प्रत्याख्यानं भवितुमर्हति इति वक्तुं शक्यते। एवमेव न केवलम् अयं जनः इत्थं वदति, अन्येऽपि शास्त्रकाराः एतस्य प्रत्याख्यानं न स्वीकुर्वन्ति। यथा तावत् तत्र हरदत्तः वर्तते, सोऽपि सम्यक्तया प्रतिपादयति। स कथयति अस्थानिवत्वादेव सिद्धं नार्थोऽनेन उच्यते सर्वत्र दीर्घान्तेषु ह्रस्वान्तेश्च इयङो कृतयोः पुनर्लघुदगुणः प्राप्नोति न च पुनरपि स्थानविद्भावः आतिष्ठातः पूर्वत्वात्। किंच यदि अतो लोपः क्रियेत जंगम इत्यत्र गमन इति उद्धा लोपः स्यात्। अथात्रानङ्गीति प्रतिशेषः तर्हि दरिदृश इत्यत्र रीदृशो इति गुणः स्यात्। देद्य इत्यत्र दीगो युङच इति युट् स्यात्। सनिस्रंस दनि ध्वंस इत्यत्र अनिताम इति उपधा लोपः स्यात्। यायावरः इत्यादिषु आकार लोपः स्यात्। यदा पुनर्योग विभागम अकृत्वा विशेष विहितः समुदाय लुक् क्रियते तदा हलचोरादेश स्थानिवत्वाभावात् उपधा लोपादयो न भवन्ति इति अवश्यं समुदायश्लुक् एषितव्यः। एवं च लोलु इत्यादपि गुणवृद्धि स्याताम् इति सूत्रमपि कर्तव्यम्। एवं रूपेण हरदत्तः तत्र स्पष्टतया एतत् सूत्रं स्वीकरोति। एवमेव तत्र न्यासकारोऽपि तथैव मन्यते, सोऽपि तद्रीत्यैव समादधाति। तद्रीत्यापि एतस्य सूत्रस्य आवश्यकता भवति।
इति सर्वं प्रतिपादयति सोऽपि। एवमेव तत्र रत्नकारः तत्र सोऽपि तथैव मन्यते। सः कथयति प्रकृतमनुसरामः परिमिजः इत्यत्र मृजे राजादौ संक्रमे वृद्धिर्वा इति कृते पक्षे परिमार्जः इति रूपान्तरं स्यात्। किंच यायाः वावाः इत्यत्र आलोपः स्यात्। न सर्वतः संज्ञापूर्वको विधिर्नित्यः इति गुणादि परिहारः सिद्ध्यति इति वाच्यम्। अगतिक गति भूतान्तां परिभाषाम् आश्रित्य सूत्र प्रत्याख्याने प्रशोदरादीन यथोपदिष्टम् इत्येतावतैव सर्वेष्ट सिद्धौ समस्त शास्त्रस्यैव प्रत्याख्येयत्वापत्तेः। न च यथोत्तरं मुनीनां प्रामाण्यम् इति दर्शः परिमार्जः इत्यादि रूपम् अंगीकर्तव्यमेव इति वाच्यम्। तो मदवर्णित रीत्या भाष्यस्य उपपन्नत्वेन तद्बलेन सूत्रकार सम्मतोदाहरणांगीकार कल्पना नौचित्यात्। एवं प्रकारेण सूत्र प्रत्याख्याने कर्तव्ये भाष्यकृता व्याकरणान्तरमेव कर्तुं युक्तम्। न च पाणिनीय प्रतिष्ठापनम् यत्र साक्षात् भगवता इष्टमेव संगृहीतम् इत्यादि उक्तः सूत्रं वा तदेकदेशो वा दूरीक्रियते तत्र यथोत्तरं मुनीनां प्रणीति भाष्यकारोक्तमेव अंगीकर्तव्यम् न तु सिद्धकृतं वार्तिकृतं वा इति सर्वं तस्मात् स्थितम् इदं सूत्रम्। तो एवं रूपेण अयमपि तथैव सूत्रस्य प्रत्याख्यानं नैव स्वीकरोति इति रत्नप्रकाशकारस्य शिवरामेन्द्र सरस्वती इति नामधेयः स विद्वान् वर्तते। स इत्थं व्याख्याति एतत् सूत्रविषये। तेन ज्ञायते यत् जंगम इत्यादि विषये अथ च तत्र मरीमृजः सरीसृपः लोलुवः पूपः इत्यादि विषये एतस्य सूत्रस्य आवश्यकता अस्त्येव। एतस्य प्रत्याख्यानं न भवति। तदा उच्यते यदा प्रत्याख्यानं न स्वीक्रियते तदा एतस्य भाष्य व्याख्यानस्य का गतिः स्यात्। यतोहि एतद् व्याख्यानं तु व्यर्थमेव स्यात्। एतस्मिन् विषये वक्तुं शक्यते। यतोहि भाष्यस्य यद् व्याख्यानं वर्तते तत् केवलं तत्स्वरूप प्रदर्शन मात्रमेव। अर्थात् यमपि पद्धतिः वर्तते यया रीत्या या यया पद्धत्या एतत् सूत्रं विनापि तथा कार्यं कर्तुं शक्यते। किन्तु एतत् एवं रूपेण योग विभाग करणं तत्र उचितं नास्ति। यतो योग विभागः इष्ट सिद्ध्यर्थं भवति। इष्टं नाम प्रयोग सिद्धि। प्रयोग सिद्धिरेव सर्वम् इष्टं भवति वैयाकरणानां कृते। तत्र सूत्र विकृतिम् अकृत्वैव यदा तादृशं योग विभागं विधाय प्रयोग सिद्धि क्रियते तदा तु तथा उचितं वक्तुं शक्यते। अन्यत्रापि भाष्यकारः योग विभागं विदधाति। किन्तु अत्र केवलं सूत्रस्य प्रत्याख्यानमेव उद्देश्यम् आदाय योग विभागं विधाय तथा व्याख्यानं यत् क्रियते तत्र कात्यायनेन तदनुसारी यद् भाष्य व्याख्यानं वर्तते तत् समीचीनं नास्ति।
यतो हि भाष्यकारस्य पक्षः एव नास्ति, भाष्यकारस्य केवलं प्रदर्शनमात्रमेव वर्तते। यथा लण् इति सूत्रविषये तत्र लणि सूत्र प्रत्याख्यान विषये भगवता भाष्यकारेण सम्यक्तया प्रतिपादितम् यत् केवलम् उच्चारणकृत गौरवमेव गौरवं न भवति, अपितु तत्र ज्ञानकृतमपि गौरवं गौरवं भवति। अतएव भाष्यकारः तत्र कथितवान् स एष सूत्रभेदेन लकारोपदेशा प्लुताद्यर्थः सन् प्रत्याख्यायते सैषा महतो वंशस्तंभा लट्वानुकृष्यते। अनेनैव कथनेन कात्यायन दृष्टा भगवता भाष्यकारेण यानि यानि सूत्राणां प्रत्याख्यानानि सन्ति तानि सर्वाणि निराकृतानि भवन्ति। एतदेव भाष्य प्रमाणं वर्तते। अत्रापि तथैव वर्तते। केवलं न धातुलोप आर्धातुकम् इति सूत्रम् अकृत्वा तत्र भिन्न भिन्न रीत्या सूत्राणां योग विभागं विधाय कथंचित् प्रयोग सिद्धि भवतु नाम, किन्तु यादृशः आयासः वर्तते योग विभागिनां करणस्य तदपेक्षया एतस्य सूत्रस्य तत्र स्वीकरणमेव वरं वर्तते इत्येव भाष्यस्य मुख्यं तात्पर्यम्। यदा मुख्यं तात्पर्यं भाष्यकारस्य दृश्यते तदा एतस्य प्रत्याख्यानस्य प्रत्याख्यानेऽपि न कश्चन दोषः। नागेशभट्टः अतएव जंगमः इत्यादि सिद्धये तत्र तथा उक्तवान् यत् अत्र समुदाय लुगेव भवति। एवं अन्यत्रापि तथा भवितुमर्हति। यदा एकत्र समुदाय लुक् आश्रियते तदर्थं तत्र यङुचितै सूत्रम् आवश्यकं भवत्येव। यदा तेनैव सर्वत्र सिद्ध्यति तत्र गुणवृद्धिवारणाय तत्र योग विभागं कृत्वा पूर्वम् अकारस्य लोप अनन्तरं यकारस्य लुक एवं रूपेण पृथक् पृथक् तत्कार्य विधानाय लुगपेक्षया या लोपापेक्षया केवलं यङः लुक करणमेव तत्र लाघवं वर्तते। अस्माद्धेतोः एतत् सूत्रं प्रत्याख्यातं तत्र भाष्यकार दृष्ट्या न च विचार दृष्ट्या भवितुमर्हति इति वक्तुं शक्यते। एवं कश्चन विचारः अवशिष्टः आसीत्। तद्विषये अयं जनः यथा शास्त्रं व्याख्यातवान्, मन्ये अन्ये ये विद्वांसः तेपि एतद्विषये सम्यक् विचारं करिष्यन्ति। केवलम् एका दिशा तत्र व्याख्यातॄणाम् अनुसारेण अनेन जनेन प्रदर्शिता वर्तते। एवमेव अन्यसूत्रमस्ति। तत्सूत्रं वर्तते किङ्गिति च इति सूत्रम्। अत्रापि इको गुणवृद्धि इति सम्पूर्णं सूत्रम् अनुवर्तते। अतएव एतस्यापि सूत्रस्य अर्थः निष्पद्यते यत् तत्र कित् प्रत्यये परे इग्लक्षणे गुणवृद्धि न भवता। अत्रापि भूयान् विचारः वर्तते। तत्सर्वम् उपस्थाप्यते। किङ्गिति प्रतिषेधे तन्निमित्त ग्रहणम्। सामान्यतया यदा किङ्गिति च इति प्रयोगः भवति अत्र कित् ङित् गित् एवं रूपेण तत्र स्वरूपं वर्तते। क च ङ च ग च एषां समाहारः किङ्गित्। अत्र यद्यपि केवलं ककारस्य ङकारस्य श्रवणं वर्तते परन्तु घकारस्यापि तत्र स्वरूपम् अस्ति। तो तत्र कङ्ग इत् यस्मिन् तत् किङ्गित् तस्मिन् किङ्गित्। अर्थात् कित् ङित्
गित प्रत्यये परे इग लक्षणे गुणवृद्धि नास्तः इति तत्र सामान्यतया सूत्रार्थ सिद्ध्यते। अतएव एतस्मिन् विषये वार्तिककारः तत्र विचारयति किंगिति प्रतिषेधे तन्निमित्त ग्रहणं करणीयम्। अर्थात तत्र यह गुणः या च वृद्धि किंगिति गित प्रत्ययं निमित्तीकृत्येव प्रवर्तते तस्यैव इग लक्षणयोः गुणवृद्ध्योः प्रतिषेधः अनेन सूत्रेण भवति। किंगिति प्रतिषेधे तन्निमित्त ग्रहणं कर्तव्यं किंगित निमित्ते ये गुणवृद्धि प्राप्तः तेन भवतः इति वक्तव्यम् इति भाष्यकारः व्याख्याति एतद्वार्तिकम्। अर्थात किंगिति प्रतिषेध अर्थात किंगिति च इति सूत्रेण यः प्रतिषेधः भवति तत्र तन्निमित्त ग्रहणं कर्तव्यम्। अर्थात कित प्रत्यय निमित्तः यः गुणः या च वृद्धिः गित प्रत्यय निमित्तः यः गुणः या च वृद्धिः गित निमित्तः यः गुणः या च वृद्धिः तन्निमित्त के ते गुण वृद्धि न भवतः एवं रूपेण एतस्य व्याख्यानं करणीयम्। प्रश्नः भवति अत्र निमित्त ग्रहणस्य प्रयोजनं किं वर्तते, कथम् अयं विचारः क्रियते। तदा स्वयमेव वार्तिककारः उदाहरणं प्रस्तौति उपधारोरवीत्यर्थम् उपधार्थं रोरवीत्यर्थं च। अर्थात यत्र उपधायाः गुणः प्राप्नोति एवमेव तत्र रोरवीति एवं तत्र अयं प्रयोगः वर्तते यङ्लुगन्तस्य तद् विषये च। उपधार्थं तावत् भिन्नः भिन्नवान् इत्यत्र किं भवति भिदधातोः क्ता प्रत्ययः भिदता इति भवति तवत् प्रत्यये भिदतवत् इति भवति। अत्र रदाभ्यां निष्ठात्वनः पूर्वस्य च दः इति सूत्रेण दकारस्य स्थाने तकारस्य स्थाने च नकारे सति भिन्नो इति भवति एवमेव भिन्नवान् इति भवति। अत्र यः उगन्त लघुबुध सूत्रेण गुणः प्राप्यते तस्य किंगित् इति सूत्रेण निषेधः भवति। अतएव भिन्नवाति रूपं निषेध्यते। अत्र प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति अर्थात् तत्र गुणस्य निषेधः कथं न स्यात्। तदा एतस्य समाधानं विदधाति किंगित्युच्यते तेन यत्र किंगित्यनन्तरो गुण भाव्यस्ति तत्रैव स्यात्। किंगिति इत्यत्र तत्र औपश्लेषिका सप्तमी वर्तते। किंगित प्रत्ययाव्यवहित पूर्वत्व विशिष्टस्य इगन्तस्य अंगस्य गुणः वृद्धिर्वा न भवतः एवं रूपेण एतत् सूत्रं स्यात्। भिन्नवान् इत्यत्र किं वर्तते किंचित् प्रत्याव्यवहित पूर्वत्व विशिष्टः इक एव नास्ति तर्हि अत्र गुणः प्राप्तिरेव नास्ति प्राप्तौ सत्यां निषेधः अतः निषेध विधानमेव अत्र व्यर्थं स्यात्। केवलं यत्र किंचित् प्रत्याव्यवहित पूर्वत्व विशिष्टः इक वर्तते तत्रैव स्यात् निषेधः। यथा चितं स्तुतम् इत्यत्र चीचयने धातोः सुयसवने धातोः अत्र प्रत्यय कृते सति अत्र कित् प्रत्ययः भवति अत्र ता प्रत्ययः तदव्यवहित पूर्व विशिष्टः इगन्ताङ्गं भवति ची इति तद् घटकः यः तत्र अन्त्यः इकारः तस्य गुणः प्राप्यते अनेन सूत्रेण निषिध्यते एवं रूपेण अत्र एतद् उदाहरणं तदा भवितुमर्हति। किन्तु अत्र भिन्नवान् इत्यत्र न स्यात्
अभिहित पूर्वत्व विशिष्टस्य अंगस्य अन्ते तत्र इकः अभावात् अतः अत्र तन्निमित्त ग्रहणं क्रियते। यदा तन्निमित्त ग्रहणं क्रियते तदा अत्र कितकित निमित्त अत्र गुणः पुगन्त लघु सूत्रेण प्राप्नोति। तदा एतत् सूत्रस्य अर्थः स्यात् कितकित निमित्तकः यः गुणः सः तत्र उपधाभूतः यः इक् तस्य स्थाने भवति एवं रूपेण तत्र अर्थः भवितुं स्यात्। अत्रोच्यते पुनः ननु च यस्य गुणः उच्यते तस्य किंचित् परत्वेन विशेषयिष्यामः। पुगन्त लघुपदस्य गुणः उच्यते तच्चात्र किंचित् परम्। अत्र एवं तत्र कथयति यस् ननु च यस्य गुणः क्रियते तत् किंचित् परत्वेन विशेषयिष्यामः। अर्थात् तत्र सति सप्तमी आश्रेणीय यत् किंचित् प्रत्यये परे पुगन्तस्य लघुपदस्य च यः इक् तस्य गुणः भवति एवं रूपेण तत्र विचारः क्रियते चेत् तर्हि न दोषः अत्र अत्रापि तत्र निषेधः भवितुम् अर्हति। एवं रूपेण कश्चन तत्र विचारः भवितुम् अर्हति इति भाष्यकारः तं विचारं इत्थं प्रदर्शितवान्। पुनः तत्र भिन्नः विचारः आगच्छति। पुगन्त लघुपदस्येति नैवं विज्ञायते पुगन्तस्य अङ्गस्य लघुपदस्य चाङ्गस्य। अयं विचारः पूर्वमपि समागतः इको गुणवृद्धि इति विषये। अत्र उच्यते पुगन्तस्य अंगस्य लघुपदस्य चाङ्गस्य अयम् अर्थः एतस्य न करणीयः पुगन्तलघुपदस्य सूत्रस्य। किं तर्हि पुकि अन्तः पुगन्तः लघ्वी उपधा इति लघुपधा पुगन्तस्य लघुपधः च पुगन्तलघुपधम् पुगन्तलघुपधस्य च। अत्र पुकि अन्तः पुगन्तः इति अत्र समासः एवं लघ्वी उपधा लघुपधा एवं रूपेण समासः पुगन्तं च लघुपधा च। अत्र अनयोः समाहारः पुगन्तलघुपधम् पुगन्तलघुपधस्य तस्य पुगन्तलघुपधस्य च गुणः भवति एवं रूपेण उच्यते। तो पुकि अन्तः यस्य स पुगन्तः यः पुकि परे अन्तः यः वर्तते। तो पुकि परे अन्तः अत्र भवति यदा क्नोपयति इत्यादि स्थलेषु। अत्र लघुपधा वर्तते लघ्वी उपधा अत्र लघ्वी उपधा वर्तते एव भिद इत्यत्र। तर्हि अत्र स्वयमेव गुणस्य प्राप्तिर्भवति तन्निषेधार्थम् एतत् सूत्रं चरितार्थं वर्तते। अतः तन्निमित्तग्रहणस्य आवश्यकता नास्ति। अवश्यं च एतदेवं विज्ञेयम् अंग विशेषणे ही सति प्रसज्येत भिन्नत्ति विनच्छिन्न। तदा अंग विशेषणे तदा भवति तर्हि भिन्नत्ति छिन्नत्ति इत्यत्रापि स्यात्। अतः अंग विशेषणं न क्रियते एवं तथा व्याख्यानं क्रियते। एवमेव रोरवीत्यर्थम् त्रिधा बद्धो वृषभो रोरवीति। अत्र रोरु इति भवति अत्र ईडागमः भवति अथ च अत्र गुणः भवति गुणे सति रोरवीति इति रूपं सिद्ध्यति। अत्रापि तत्र यतो यङः लुक् वर्तते अत्र ङित् परे मत्वा अत्रापि निषेधः स्यात्। किन्तु अत्र यः गुणः प्राप्नोति स यङ् निमित्तकः नास्ति। यङ् परे इति उच्यते तथा तत्र प्रत्यलोप प्रत्यलक्षणम् इति सूत्रेण यगमादाय तथा वक्तुं शक्यते। अतः एतस्यापि सिद्धिर्न स्यात्। यदा तन्निमित्तग्रहणं क्रियते अत्र गुणः यङ् निमित्तकः नास्ति अपितु ति निमित्तकः वर्तते। अतः किङित्यय सूत्रस्य अत्र प्रवृत्तिर्न भवति। हेवत्युच्यते यदि तन्निमित्तग्रहणं क्रियते श च ङन्ते दोषः स्यात्। अर्थात् श प्रत्यय परे चङ् प्रत्यय परे दोषः भवति तन्निमित्तग्रहणं क्रियते। यथा
रियति पीबति धीवति प्रदुद्रुवत् प्रासुस्रुवत् अत्र न प्राप्नोति। यदा अत्र यतो हि अत्र रि धातुः रिंग तत्र वर्तते रि धातु पी धातु धी धातु तुदादिगणे पठितः वर्तते। तत्र लट् लकारे तिप् प्रत्यये रीति पीति धीति एवं रूपं भवति। अनन्तरम् अत्र उदादिभ्यः श इत्यनेन श प्रत्ययः भवति। शकारस्य संज्ञां जातायां रि आति पी आति धी आति इति जायते। अत्रापि तत्र शकारस्य तत्र षित्वात् तस्य सार्वधातुक संज्ञा जायते। अथ च श प्रत्ययः अपि सार्वधातुकः भवति। सार्वधातुक गिद्वद्भावः भवति। तेन तस्मिन् परे अत्र प्राप्तः यः गुणः वर्तते तस्य निषेधः भवति किञ्चित् सूत्रे। तेन एङादेशे सति रियति पीयति धीयति एवं रूपम् एतेषां निष्पद्यते। एवमेव द्रु धातोः श्रु धातोः अत्र चङि सति लुङ् लकारे अत्रापि ङित् मत्वा अत्र गुणाभावः। तेन उमगादेशे प्रादुद्रुवत् प्रासुस्रुवत् एवं रूपं निष्पद्यते। अत्र यदि तन्निमित्तं ग्रहणं क्रियते तर्हि तन्निमित्त ग्रहणस्य अत्र षत्वात् तन्निमित्त ग्रहणं क्रियते शचगन्ते दोषः। अत्रापि ति इतिम् आदाय अत्र गुणः स्यात् ति प्रत्ययमादाय ति निमित्तकं गुणः तत्र स्वीक्रियेत तर्हि तादृशः दोषः स्यात्। अतः तन्निमित्त ग्रहणम् अत्र आवश्यकं नास्ति। अत्र ति निमित्तम् आदाय अत्र तत्र सार्वधातुकस्य इति निषेधेऽपि पुगन्तलघूतै सूत्रेण अत्र गुणस्य प्रवृत्तिः स्यात् इति विषयमादाय तन्निमित्त ग्रहणं क्रियते। तत्र शचगन्ते दोषः इत्यत्र वदति। एतस्य विषये तत्र स्वयमेव वार्तिककारः समादधाति शचगन्तस्य अन्तरङ्गलक्षणत्वात् तत् इयोगोः कृतयोः अनुपधत्वात् गुणो न भविष्यति। अत्र गुणः प्राप्नोति उवङ् प्राप्नोति। अत्र इयङ् उवङ् तत्र अंतरंगम वर्तते। कथम अंतर्भूत निमित्तकत्वम अंतरंगत्वम बहिर्भूत निमित्तकत्वम बहिरंगत्वम। अंतर्भूत निमित्तकत्वम आदाय एतस्य अंतरंगत्वात् अत्र इवं उवं आदेशो भवतः अनन्तरम् अनुपधत्वात् गुणो न भविष्यति। अनुपधत्वं कथम यतः उवं इयं उवं इत्यत्र या घटकस्य अकारस्य वा घटकस्य अकारस्य सत्वातरस्थनिभाव स्थानीयभावात् अत्र तादृशी प्रवृत्ति न स्यात् समाध्येतोः अत्र गुणो न भविष्यति। केवलम् इयं उवं भवति एवं रूपेण तत्र समाहितम्। अतः तत्र दोषः नास्ति। पुनः तत्र विचारः भवति एवं क्रियते चेत् तन्निमित्त ग्रहणम् एवं क्रियते चेदं तन्निमित्त ग्रहणम् न च कश्चित् दोषो भवति। अर्थात एतत् सर्वं विचार्य अत्र निश्चीयते यत् एतस्मिन् सूत्रे तन्निमित्तं ग्रहणं करणीयमेव। तन्निमित्त ग्रहणे कुत्रापि दोषः न भवति। इमानि च भूयः तन्निमित्त ग्रहणस्य प्रयोजनानि अन्यानि भवन्ति। हतः हथः उपोयते औयत लौयमानिः पौयमानिः ने निक्ते। हतः अथः अत्र हन धातोः रूपं वर्तते। अत्र हतः हतः हन्ति हतः घ्नन्ति हंसि हतः हत् एवं रूपेण वर्तते। अत्र
यतो यत्र हन् धातोः लट् लकारे द्विवचने यदा तस् प्रत्ययः भवति हनतस् इति भवति नकारस्य लो तत्र शप शप इत्यस्य अधिपतिभ्यः शप इति लोपे शप निवर्त्यते तत्र नकारस्य लोपे कृते हतः इति भवति एवं तत्र मध्यम पुरुष द्विवचने हथा इति रूपं वर्तते एवमेव उपोयते इति रूपं जायते अव्यत इति रूपं जायते लौयमानिः इत्यत्र पौयमानिः इति रूपं जायते लूयमान इति शब्दात् पूयमान इति शब्दात् तत्र अति इति सूत्रेण तद्धिते प्रत्यय कृते आदिवृद्धौ सत्यां लौयमानिः पौयमानिः इति रूपं भवते एवं निज धातोः तत्र यंग लुकी ने निक्ते इति रूपं भवति तो अत्र सर्वत्र तन्निमित्त ग्रहणादेव तत्र तथा भवति यतो हि अत्र तन्निमित्तमादाय अर्थात कित गिद गिद निमित्तम निमित्ते इग लक्षणे गुणवृद्धि नास्ति यदा इत्थं स्वीकृत अत्र दोषः न स्यात् अन्यथा हतः हतः तत्र अकार विधानम् उपोयते अव्यत इत्यत्र गुणस्य विधानम् उपोयते इत्यत्र गुणस्य विधानम् अव्यत इत्यत्र वृद्धेः विधानम् लौयमानिः पौयमानिः इत्यत्रापि विधानं वर्तते नैनिक्ते इत्यत्रापि गुणस्य प्राप्तिर्जायते एतेषां सर्वेषां तत्र विधानं निषेधो वा तत्र तन्निमित्त ग्रहणे प्रवृत्ते अन्यथा अत्र न स्यात् यतो हि अत्र अकार विधानं यद् वर्तते हतः यदा तत्र किद् निमित्तक तत्तादृशं विधानं तत्र उपोयते इत्यत्र यत् गुण विधानं वर्तते तदापि तन्निमित्त पूर्वकं विधानं नास्ति अव्यत इत्यत्र लौयमानि पौमनित्र सर्वत्र तत्तत् किद् प्रत्यय निमित्तकं गुणस्य निमित्तकस्य गुणस्य वृद्धेर्वा विधानं नास्ति अतः अत्र दोषः न प्रवर्तते अन्यथा तन्निमित्त ग्रहणं चेत् न क्रियते तत्र सत्य सत्यमे चेत् स्वीक्रियते तर्हि यत्रापि दोषः स्यात् अतः तन्निमित्त ग्रहणं करणीयम् एतस्मिन् विषयेपि भाष्यकारः तत्र एतानि यानि प्रयोजनानि अत्र दत्तानि तेषां सर्वेषां प्रयोजनानां निरासं विदधाति भाष्यकारः सः कथयति नैतानि सन्ति प्रयोजनानि यतो हि सर्वेषां तत्र पृथक् पृथक्तया तत्र विचारं विदधाति यथा हतो हथा इति अत्र हतः इत्यत्र अथ च हथः इत्यत्र किं भवति एतस्मिन् विषये समाधानं विदधाति अत्र प्रसक्तस्य अनभिनिर्वृत्तस्य प्रतिषेधेन निवृत्तिः शक्या कर्तुम् अर्थात प्रसक्तस्य अनभिनिर्वृत्तस्य यत् प्राप्तं भवति तस्य अनभिनिर्वृत्तस्य तत्र प्रतिषेधे निवृत्ति शक्या कर्तुं किन्तु यदा प्राप्तमेव नास्ति तस्य अनभिनिर्वृत्तमपि वर्तते तत् अभिनिर्वृत्तं वर्तते तस्य तत्र प्रतिषेधः कथं स्यात् यतो हि यत्र यः अकारः वर्तते हतः अत्र केनापि सः अकारः विहितः नास्ति अपितु स्वयमेव सः वर्तते अतएव भाष्यकारः कहति अयं च धातुवस्थायाम् एव अकारः सः अकारः केना विहितः नास्ति चेत् विहितः स्यात् तदा इत्थं वक्तुं शक्येत किन्तु एवं नास्ति अतः अत्र कश्चन दोषः न वर्तते एवमेव उपोयते अव्यत लौयमानिः पौमानिः इत्यत्रापि यः अत्र गुणः भवति उपोयते इत्यत्र आद्गुणः सूत्रेण गुणः जायते अव्यत इत्यत्र अत्रापि वृद्धिरेति सूत्रेण भवति
लौयमानि पौमानि इत्यत्र वृद्धि तत्र तैते शचामादेः इति सूत्रेण जायते। अत्र गुणवृद्धि बहिरंगः वर्तते, अंतरंगः प्रतिषेधः वर्तते। असिद्धं बहिरंगम अंतरंगे, अर्थात यदा एतत् सूत्रं किंचित् सूत्रं तत् गुण निषेधाय वृद्धि निषेधाय गच्छति, तदा तत्र गुणः एव न भवति, वृद्धिरेव न भवति, तस्य असिद्धत्वात्। अतः तत्र सः गुणं नैव पश्यति, वृद्धिं नैव पश्यति। तो कस्य निषेधं विदध्यात्? अस्माद्धेतोः अत्र एतान्यपि उदाहरणानि एतस्य न भवन्ति। तर्हि नैनिक्ते इत्यस्य का कथा स्यात्? तो परेण रूपेण व्यवहितत्वात् न भविष्यति। अत्र निक्तो निज इति यद् वर्तते, गुणो यङ्लुको इति सूत्रेण यद् गुणविधानम् अत्र वर्तते, तत्र परस्य निज इति रूपस्य व्यवहितत्वात् तस्य निषेधः न भवति। एवं रूपेण तस्य समाधानम् अत्र भाष्यकारः स्वयमेव कृतवान्। अतः तन्निमित्तग्रहणम् आवश्यकमेव इति वक्तुं शक्यते इति विचारे। अत्र उपधा विषयेपि यतोहि विचारः सञ्जातः, तो हि तत्र ये दोषाः दत्ताः सन्ति, तत्र उपधा विषये उपधारोरवित्यर्थम् एवं रूपेण उपधा विषय विचय उपधार्थेन तावन्नार्थः। उपधा ग्रहणं यद् वर्तते तदपि तत्र आवश्यकं नास्ति। धातोरिति वर्तते, धातोः अधिकारः वर्तते, तो धातुं किञ्चित् परत्वेन विशेषयिष्यामः। अर्थात् किञ्चित् परे यः धातुः एवं रूपेण व्याख्यानं क्रियते। तो उपधार्थेन तावन्नार्थः धातुः यः भवति, तो धातुः यः इक् तस्य गुणः भवति, तस्य किञ्चित् प्रत्यये परे निषेधः भवति। अत्र दोषः न भवति, अत्र आक्षेपः भवति। यदि धातुः विशेष्यते विकरणस्य न प्राप्नोति, धीनुतः सुनुतः सुनीतः पुनीतः लुनीतः पुनीतः, अत्र चीचयने धातोः तत्र श्नु प्रत्ययः भवति, तत्र तस् प्रत्ययः तस् प्रत्ययः अर्धातुकः। चिनोति चिनुतः चिन्वन्ति, सुनोति सुनुतः सुन्वन्ति, लुनाति लुनीतः लुनन्ति, पुनाति पुनीतः पुनन्ति। अत्र लुनीतः पुनीतः सुनुतः, अत्र तस् प्रत्यये परे चतुर्षु स्थलेषु गुणस्य प्राप्तिर्भवति। केन सूत्रेण? सार्वधातुकार्धातुक सूत्रेण। तो इतस् इत्यस्य सार्वधातुक संज्ञा वर्तते। तर्हि सार्वधातुकार्धातुकयोः इत्यनेन विकरण घटकः यः नु घटकः उकारः, नि घटकः ईकारः, तस्य गुणः स्यात्। तस्य गुणस्य च निषेधः भवति किञ्चित् सूत्रेण। कथं? तर्हि यः तस् प्रत्ययः सा सार्वधातुक संज्ञा, स च अपित् वर्तते। अपित् सार्वधातुकं ङित् भवति, असार्वधातुकम् इति सूत्रेण। तस्मिन् ङित् परे अस्य नु घटकस्य उकारस्य विकरणस्य श्नु तत्र घटकस्य उकारस्य नु घटकस्य उकारस्य नीतः पुनीतः इत्यत्रापि लुनीतः पुनीतः इत्यत्रापि नि घटकस्य ईकारस्य अत्र यः गुणः प्राप्नोति, तस्य निषेधः भवति। विकरणं तत्र धातुर्विशेषते चेत् अत्र विकरणस्य प्राप्ता यः गुणः तस्य प्राप्तिरेव न स्यात्, तर्हि तथा निषेध विधानं व्यर्थं स्यात्। तदा उच्यते नैष दोषः विहित विशेषणं करणीयम्। अर्थात धातुर्विहितः यः किञ्चित् प्रत्ययः तस्मिन् परे न भवति। अत्र धातोर्यो विहितः, तो धातोर्विहितः इत्यत्र तत्र तर्हि धातोरेव न प्राप्नोति। तो एवं तत्र धातोर तथा उच्यते नैवं विज्ञाते धातुर्विहितस्य किञ्चित् परे। तर्हि धातुर्विहिते किञ्चित् प्रत्यये परे एवं रूपेण व्याख्यानं यदा क्रियते तदा कश्चन दोषः न भवति। एवं भूतः अनेके विचाराः अत्र आगच्छन्ति। ततः तस्मिन् विषयेपि अत्र भाष्यकारः तत्र प्रतिपादयति, यतोहि स विचारः तत्र समयसाध्यः वर्तते। तस्य सर्वस्य विचारस्य
स्थितिः अद्यैव न भवितुमर्हति। अतएव अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतम्, जयतु भारतम्।